गच्छामि बुद्धं शरणं गच्छामि बुद्धं शरणं गच्छामि बुद्धं शरणं गच्छामि संघं शरणं गच्छामि संघं शरणं गच्छामि संघं शरणं गच्छामि धर्मं शरणं गच्छामि अहिंसा धर्मं शरणं गच्छामि अहिंसा धर्मं शरणं गच्छामि ज्ञानं शरणं गच्छामि ज्ञानं शरणं गच्छामि पिरामिड ध्यानं शरणं गच्छामि पिरामिड शक्ति शरणं गच्छामि पिरामिड शक्ति शरणं गच्छामि शाकाहारं शरणं गच्छामि शाकाहारं शरणं गच्छामि ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः सर्वप्राणिकोटि सुखिनो भवन्तु सर्वप्राणिकोटि सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु శాఖాహార ర్యాలీలో పాల్గొన్న పిరమిడ్ మాస్టర్లందరికీ పేరు పేరున ధన్యవాదాలండి. అలాగే హాస్టల్ మాస్టర్స్ ఈ ర్యాలీలో పాల్గొన్న